सहाय।
सत्यं ब्रह्मवदिष्यामि सत्यं वदिष्यामि सत्यं वदिष्यामि तन्नामवदो तद्वक्तारमवदो अवदमान अवदवक्तारम् ओम शान्ति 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 ओम शन्ना मित्रसं वरुणः शन्ना भवत्तर यमा शन्ना इन्द्रा बृहस्पतिः शन्ना विष्णुः क्रमः नमः ब्रह्मणे नमस्ते वाय त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मवादिहम् परमवादिहम् सत्यमवादिहम् तन्नामावीर तद्वक्तारमावीर आवीन्मा आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ नमो वाचे याचोदिताय चानुदितास्यै वाचे नमो नमो वाचे नमो वाचस्पतये श्वमिदं जगद कर्मगन्धश्च भूर्यश्च शर्म ब्रह्म प्रजापदे भूतं वदिष्ये भुवनं वदिष्ये तेज वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये भक्त्यं वदिष्ये भस्मानमिदमुपस्करणमुपस्तुरमुपस्करणं मे प्रजाये बहूनां भूयादुपस्करणमहं भजाये बहूनां भूयादं मधुमनिष्ये मधुगणिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदीन् देवे भोवाचमुद्यादगोदस्थान्याम् मनुष्येभ्यस्थं मा देवावन्दुसाभायै पितरोर्मदन्तु ॐ शान्ति शान्ति शान्तिः दक्षयारावृणीमहे गातं यज्ञाय गातं यज्ञपदये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुभेभ्यः ऊर्ध्वं जगातु भोभजं शन्नो नस्तु द्विपदे शुञ्जपुष्पदे ॐ शान्ति शान्ति शान्तिः भूयास्मान्वयं दृष्टः प्रदेष्टावन्त भूया
कनकवर्णम कनकाधरसन्निभम् चतुर्मुखम् बाह्वष्टकम् अष्टनेत्रम् चतुष्टयनादाभुजम् श्रवणाष्टकम् बृहत्कण्ठम् विस्तीर्णहृदयम् एकपादम् त्रिनेत्रोपचोभिधम् पद्मच्छत्राभिवलयम् पूर्वाभिमुखम् रक्तवर्णम् साञ्जलिहस्तम् हरिपदारविन्दसेवाभिहृदयम् ऋग्वेदस्वरूपम् ॐ अग्निमे पुरोहितैर्यज्ञस्य देवमृत्युजम् अहतारं रत्नदातामम् इन्द्रदैवत्यम् दक्षिणाभिमुखम् सुप्रसन्नम् धूम्रवर्णम् रौद्रखेदनटनम् यजुर्वेदस्वरूपम् वाजवस्थ देवोपस्थमिता प्राप्तयतुश्रेष्ठरमायकर्मणिपत्यौ दैत्यसंहारकम् दंश्वाकरालवदनम् पश्चिमाभिमुखम् श्वेतवर्णम् रजताजलसन्निभम् ऊर्ध्वकेशम् कुण्डलालङ्कृतम् सामवेदस्वरूपम् ओमग्नाजाहि वेत्तये गृणानो हव्यदातये निहोता सत्यबर्हिषि वरुणाधिपत्यम् उत्तराभिमुखम् पीतवर्णम् नानामणिगणोज्ज्वलमगुणम् सुप्रशान्तम् प्रसादानुग्रहकरम् अथर्वेदस्वरूपम् ॐ शन्नो देवीरभिष्टाय आपो भवन्तु पीतये शय्योरभिस्रावन्तु नः कुबेराधिपत्यम् कुशलामविराजितम् महादेवयष्टिम् समस्तदेवगणपरिवेष्टिरम् दैत्यदानवभयङ्करम् पातालान्तरपादपीठम् मध्यलोकमध्यप्रदेशम् ऊर्ध्वलोकोत्तराङ्गम् सहस्रकोट्यर्कतेजसम् महागिरिगह्वरणाभिरन्ध्रम् चतुर्दशभुवनाकारमहोदरम् दीर्घदीर्घोर्भुजदानोभिङ्गाङ्गुल् अन्धस्मरणपूर्वकम् बद्धाञ्जलिम् मुसलखड्गशङ्खचक्रशाङ्गादिशस्त्रशोभिरम् विष्णुपार्श्वेश्वरम् लोकानुग्रहकरम् विष्णुपुरोभागकनकवेदुकोपरदौ स्थितम् महावैरसान्निध्यम् कामिदोर्थवरत्पदम् तेन पवित्रेण शुद्धेन भूत् अतिमात्मानमरादिन्दरेम ज्योतिष्पध्यादमानम् महस्वद् अमृतस्य धारा बहुधा दोहमानम् शरणम् नो लोके सुधिदाम् दधातु
ब्रह्मोत्सव यागकर्मणि ध्वजारोहण काले तिथिवार नक्षत्र योगकरण राहुकाल दुर्मुहूर्त वर्ज्य गुलिककालादि सकल दुष्टारिष्ट दोष निवृत्तिद्वारा सर्वे ग्रहाः शुभ एकादश स्थान फलदाः प्रदातृ सिद्ध्यर्थं ग्रहप्रीतिं हिरण्यरूपेण करिष्ये हिरण्यगर्भ गर्भस्थं हेमबीजं विभावसोः अनंतपुण्य फलदं अतःशान्तिं प्रयच्छ मे इदं ध्वजारोहण काले सूर्यादीनां नवानां ग्रहाणां शुभ आनुकूल्य फल अवाप्त्यर्थं ग्रहप्रीति प्रत्याम्नायं यत्किञ्चित् हिरण्यं नानागोत्रेभ्यः श्रीवैष्णवेभ्यः तेभ्यः तेभ्यः संप्रददे नमः। प्रियता Thank you.
सुदिनं तदेव तारा बलं चंद्र बलं तदेव विद्या बलं दैव बलं तदेव लक्ष्मी पते तेंग्र युगं स्मरामि श्रीमत्सुतावाद्य सुतादिनाद पादारविन्दार्चन तत्परस्सः सवैनतेयो विनदात्मजोऽसौ गगेश्वरो नः सुपमादनोऽतु सावधानास्तु रक्नेः सावधानाम् सुमूर्तेः सावधानाम् श्रीलक्ष्मीनारायण ध्याना सावधाना सुदीर्घनाथा पुनदारु वक्त्रप्रपन्ननेत्राम्बुजगाम्भीरम् जः अनन्यथाधार विक्रमाद्य खगेश्वरो नः सुभवादनोऽतु सावधाना सुलग्नेः सावधाना सुमुहूर्तेः सावधाना चक्षुश्रवचक्ष दक्षस्वपक्ष संक्षोभितयक्ष राक्षसः चक्षुश्रवाध्यक्ष कलिङ्ग रक्षकः खगेश्वरो वः शुभमातनोतु सावधाना सुलग्नेः सावधाना सुमुहूर्तेः सावधाना श्रीलक्ष्मी नारायण ध्याना सावधाना सुवर्णवर्णभुजगोपवेदीनागान्धगोविस्तुरः सुवर्णः वीकरेन्द्र भरणाञ्चिताङ्गो मनोज्ञ सौवर्ण किरीटधारी महानुभावो भगवत् प्रपन्नः खगेश्वरो वः शुभमातनोतु सावधाना सुलग्नेः सावधाना सुमुहूर्तेः सावधाना श्रीलक्ष्मीनारायण ध्याना सावधाना हरिम प्रसङ्ग प्रजात्मचर्यः जगद्भिरान्तगुणाम्बुराधिः स्वभग्नविख्यासितरिक्तदान्तः खगेश्वरो नः शुभमादनोतु सावधाना सुलग्नेः सावधाना सुमुहूर्तेः सावधानाः ज्ञानसम्पन्नमतिः प्रपन्ना लक्ष्मीकटाक्षाञ्चित पुण्यमूर्तिः हरिप्रियो वैष्णवधर्मवेदी खगेश्वरो वः शुभमातनोतु सावधानास्तु लग्नेः सावधानाः सुमुहूर्तेः सावधानाः श्रीलक्ष्मीनारायण ध्याना सावधानाः तार्क्ष्यो गुणाढ्यो बलवान् गुणानः सत्यौवनः कामधुरो गुणज्ञः स्मृतिस्मृज्ञो भगवान् निदान्तः खगेश्वरो नः शुभमादनोतु सावधानाः सुलग्नेः सावधानाः सुमुहूर्तेः सावधानाः समस्तमौनिवृन्दारकवन्दनीय पादारविन्दयुगलस्याम् नूपुरपीताम्बरश्रीवत्सगौस्तुभाम् मकरकुण्डलमण्डितस्याम् सुदर्शन पाञ्चजन्यगता पद्माङ्कित परिशोभितस्याम् कनककमलकल्हार तुलसीपूगपुन्नाग जाति मरुवकाशोकादिनानाविध परिमल पुष्प मालालङ्कृतस्याम् भोगीन्द्र भोगशयनस्याम् अस्य देवदेवस्य भगवतो नारायणस्याम् पञ्चबाणतूणीर सदृश जङ्घाद्वयस्याम् करिकरभपीन वृत्ताजरोद्वयस्याम् पूर्णशशाङ्कबिम्बसुन्दरमुखारविन्द सम्पत्करस्याम् प्रणतजनसम्पत्करस्याम् श्री वराम वैदेही समेतस्य श्री रामचन्द्रस्वामिनः नवदिन ब्रह्मोत्सवार्थम् आद ध्वजदण्डाग्रमण्डिताम् ध्वजदण्डाग्रप्रतिष्ठितपीठे आधारशक्तिकूर्मवराद्यष्टदिग्गजोपरि प्रतिष्ठिते आधारशक्तिवरा हिरण्यरत्नबीजोषरत्नगर्भृतमेखलात्रयोद्भासित पीठोपर्यष्टदलकमलकर्णिकायाम् दर्भमालालङ्कृत ध्वजदण्डाग्रमण्डितघटितसूत्रप्रोतसङ्घटित किङ्किणीघण्टाङ्कितध्वजस्तम्भे तिथिवारनक्षत्रयोगकरणलग्नहोरात्रेक्काण नवांश द्वादशांश त्रिंशांश शुभषड्वर्गबलयुते लग्ने वैनतेयपटमारोहयामि ध्रुवात्योर्ध्रुवा पृथिवीम् ध्रुवम् विश्वमिदम् जगदे ध्रुवाः पर्वता इमे
ध्रुव राजा विशा वयम इहैवैभिराज्ञसिष्टा पर्वत इवाविदातलि इन्द इवैह ध्रुवस्तिष्ठ इह राष्ट्रमुधारय अभिविक्रमवन्यत अथरे सन्दुषप्रव इन्द इव वक्त्रहाभिष्ठ अवहक्षेत्रानि सन्दयन्न इन्द एन मरुधरवे ध्रुवं ध्रुवेण हैहा तस्मै देवा अभिब्रवन् अयं जब्रह्मरसभिः ॐ नमः भगवते महागरुडाय पक्षीन्द्राय विष्णुवल्लभाय कैलाक्य परिपूर्णिदाय उग्रभयङ्कर कालानवरूपाय वज्रनखाय वज्रमुखाय वज्रमुच्छाय वज्रवक्षानल श्रीराय वज्रदन्ताय ॐ ऐं ऐं वां ह्रीं महागरुडाय अस्मिन्नाभिया विष दुष्टानां विहन्नाथगनाथग प्रलोणां विजं नारगदारय सर्वविहन्नाथगनाथय हर हर दः भस्मे गुरु स्वाहा ॐ नमो अष्टगुणनागभूषणाय शौरितलिप्ताङ्गाय सप्तपादावासिने जगद्विष्णवद्धरणाय महातैल विशालगोत्राय अरुणाभृतय पुरुषोत्तमवाहनाय विरतानन्दकराय त्रैलोक्यपरिपूरिताय उग्रभयङ्कर कालानवरूपाय कराय देवदानवगान्धर्वमदवथनाय भस्मे गुरु स्वाहा Yeah.
విక్షేప తరంగా నిల సంపదాం నిరస్తాసుర సంత్రాస సమరే శత్రు సూదనాం అస్మాద్దినాత్ సమారభ్య యావత్ తీర్థ దినాన్ దివం సన్నిధిం కురు బక్షీంద్ర రాజ్ఞో జనపదస్య చ గ్రామస్య యజమానస్య వైష్ణవానాం మహేశ్వరనాం దేవస్య భగవతో నారాయణస్య శ్రీయః పతేః పురుషోత్తమస్య శ్రీ సీతాలక్ష్మణ హనుమత్ సమేత శ్రీరామచంద్ర స్వామినః నవదిన బ్రహ్మోత్సవ ధ్వజారోహణ ముహూర్త సుముహూర్తోస్తుతి భవంతో మహాంతోన గృహంతు లగ్నాపేక్షయా సూర్యాదీనాం నవానాం గ్రహాణాం శుభానుకూల్యం భూయాతిథి భవంతో మహాంతోన గృహంతు అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీ సీతాలక్ష్మణ హనుమత్సమేతస్య శ్రీ రామచంద్రస్వామినః నవాః ఉత్సవాంగభూత స్వస్తి పుణ్యాః వాచన రక్షాబంధన మృత్సంగ్రహణ బీజావాపన కలశారాధన నిత్యవాహనారోహణ బలిప్రదాన అవపృదాంత శ్రీకళ్యాణోత్సవ రథోత్సవ శ్రీపుష్పయాగాంతకర్మణి సర్వే నిర్విఘ్నాః నిరవచ్ఛిన్నాశ్చ భూయాసృతి భవంతో మహాంతోన గృహంతు రాష్ట్రాభివృద్ధిర్భూయాతిథి భవంతో మహాంతోన గృహంతు సుఖినో భవంతు సమస్త సన్మంగళాని భవంతు ఉపచారాపదేశేన కృతాన హర హర మయా అపదారాని మాం సర్వాం శమస్వ పురుషోత్తమాం జ్ఞానతో జ్ఞానతో వాపగతాగ్నం నగదం మయా తత్సర్వం బోధరే వాస్తు సుదుత్తా సమదర పదాం ఓమచ్చుత జగన్నాథ మంత్ర అనేన ధ్వజారోహణేన శ్రీరామచంద్ర సుప్రీత సుప్రసన్నో వరదో భవతు రామచంద్ర ప్రియత వాద్యం Yeah.
भगवतो नारायणस्य श्रीः पदेः पुरुषोत्तमस्य श्री सीता लक्ष्मण हनुमत समेत श्री रामचंद्र स्वामिनः नवदिन ब्रह्मोत्सवांगत्वेन अष्टदिग्बंधनं करिष्ये।
ध्वज पताका शोभित मंगल पाठक वाक्य वृंद संतान कुमर आकाश माकूरयन रजत गिरीशिखर सदृश मैरावत अंजलि अत्यदेव देवस्य भगवतो नारायणस्य यः पुरुषोत्तमस्य श्री सीतालक्ष्मणस्य श्रीरामचन्द्र स्वामिनः नमः महोत्सवार्थं संविधानं विदत्ता समतालः ललितरागः
ಸಂಸ್ಕೃತ ಧರ್ಮಮೂರ್ತೆ ಧರ್ಮರಾಜ್ಯಕ್ಕೆ ಹೆದರ್ಗಾಮರ ಧರ್ಮರಾಜ ಓಂ ಭೋ ವೈವತ್ಪದ ಧರ್ಮರಾಜ ಕೃತಾಂತಕೃತ ಪ್ರೇತಾಪರ ಕಲಯುಗೇಶು ಜರಾಯುಗಾಂಡಜಸ್ತೇಜಿತಮುಕ್ತಿಜ್ಜಾತೀನಾಂ ಅನ್ಯೇಷಾಂ ಮನುಷ್ಯಾಣಾಂ ದೇವಮನುಷ್ಯಜಂತೂನಾಂ ತತ್ತತ್ಪಾಪೋಚಿತ ದಂಡಪ್ರವೀಣ ವೀಣಾವೇಣು ಭೇದಿ ಪರಾಮೃಗಂಗ ಶೃಂಗಳಂಕ ಹೆಕ್ಕಾಕಾಹರಾದಿ ವಾಕ್ಯೆ ಅನುಗಮ್ಯಮಾನಃ ಮಹಿಷವಾಹನಮಾರುತ್ಯಾಂಜನಿಂದುರುರನ್ ಅಚ್ಯದೇವದೇವಸ್ಯ ಭಗವತೋ ನಾರಾಯಣಸ್ಯ ಶ್ರಿಯಃಪದೇ ಪುರುಷೋತ್ತಮಸ್ಯ ಶ್ರೀ ಸೀತಾಲಕ್ಷ್ಮಣ ಹನುಮತ್ಸಮೇತ ಶ್ರೀ ರಾಮಚಂದ್ರಸ್ವಾಮಿನಃ.